राम राम महोदय। राम राम महोदय। सर्वेभ्यः अष्टाध्यायीकक्षार्थं स्वागतम्। येनाक्षरसमां नाजमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। अज्ञानान्धस्य लोकस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्. First we will do the revision of the second pada. Saptamadhyaye dvitiyah padah. Those who would like to chant, kindly raise your hand. Devrata. Have you memorized Devrata? Oh, wait. Devrata. Yes महोदय. Have you memorized? Yes महोदय. Okay, then I will come to you in a few minutes. Wait. Okay महोदय. Ramakrishna Mहोदय. पाणिनीय सूत्रपाठे सप्तमाध्याये द्वितीयः पादः सिचिवृद्धिः परस्मैपदेषु अतोऽल्रान्तस्य वदव्रजहलन्तस्याचः नेटि ह्म्यन्तक्षणश्वस जागृणिष्येदिताम् ह्म्यन्तक्षणश्वसजागृणिष्येदिताम् ऊर्णोतेर्विभाषा अतो हलादेर्लघोः नेङ्वशिकृति तितुत्तरतथसि Need. नेड्वशिकृति तितुत्तरतथ शिशुरकसेषु च तितुत्तरथ तितुत्तरतथ शिशुसरकसेषु च. Just split that into two letters, a set of two तितुत्र letters. तथा Titutra शिशुसरकसेषु च. tatha si sus. That's it. तितुत्र तथा सुसरकसेषु च एका च उपदेशेनुदात्तात् स्युकः किति सनिग्रहगुहोश्च कृसृभ्रुवृस्रुवो लिटि पुनः कृसृभ्रुवृस्रुवो लिटि सीदितो तत्र निष्ठायां just a second महोदय. स्तु कृसृभृवृस्तु स्तु इति नास्ति. स्तु दृसृश्रुवो लिटि. That shruvo is not heard. तथैव कृसृभ्रुवृस्तुदृसृश्रुवो लिटि. समीचीनं खलु? सम्यक् महोदय. स्वीदितो निष्ठायां यस्य विभाषा आदितश्च विभाषा भावादिकर्मणोः क्षुब्धस्वान्तध्वान्तलग्नमुलिष्ट विदिग्धफाण्टबाढानिमन्थमनस्तमःसक्त विशिष्टस्वर स्वरानायासभृशेषु क्षुब्धस्वान्तध्वान्तलग्नमुलिष्टविरुद्धफाण्टबाढानिमन्थमनस्तमःसक्ता विस्पष्टस्वरानायासभृशेषु धृषिसि वैयात्ये दृढस्थूलबलयोः प्रभौ परिवृढः कृच्छ्रगहनयोः कषः अलम्. धन्यवादः. नमस्कारः. नेक्स्ट् सम्पूर्णं भगिनि. नमस्कार. सम्पूर्णं भगिनि. नमस्कारः. 21. अस्तु. प्रभौ परिवृढः कृच्छकहनयोः कषः कुशीरविशब्देन अर्थे संनिवित्ते
निविभ्यः अपेक्षा विदूर्ये नेरध्ययने वृत्तं बाधान्तशान्तपूर्णतस्तस्प स्पष्ट स्पष्टच्छत् सम्यक् वा महोदय? स्पष्टच्छन्नज्ञप्ताः स्पष्टच्छन्नज्ञप्ताः रूप्यमत्वरसं संभुषास्वनाम् हृषे ऋष्य not ऋष्य अस्तु क्षम्यताम् ऋष्यमत्वरसंघुष मूविङ्ग् संघुषास्वनाम् हृषेर्लोमसु अपच्छितश्च हृहवरेश्छन्दसि अपरिहृताश्च सोमे क्वरितः कथितस्तपितोत्तबित क्षत्त विखस्ताभि विचस्ताविशस्त्रुशंस्त्रुशास्त्रु तरुत्रुत रुत्रु वरु त्रुवरुत्रु वरुत्रीरुज्व लितिक्षरीति क्षमीतीव मिथ्यमि तिथि च महोदय भवान् एकवारं पठतु महोदय अहं न सम्यक् पठामि. So first I will read. Just before that, from here Vishastra onwards, there is no dirgha. That is Rikara is not dirgha. Vishastra Vishastra Shamstra Shastra Tarutra Tarutra. There also Tarutra. O is dirgha, not Tr. Tarutra Varutra Varutra. And then we have Varutri Rujvaliti. So together if we tell Grasit, just a second. Grasitas kabhitas tabhito tabhita chatta vikasta vishast. Wait. Grasitas kabhitas tabhito tabhita chatta vikasta vishastra shamstra shastra tarutra tarutra varutra varutra varutri rujvariti kshariti kshamiti vamityamiti cha. सम्यक् महोदय भवान् सम्यक् पठति. ओके अहं प्रयत्नं करोमि एकवारम्. एकवारम् अवश्यं केवलम् अभ्यासः अपेक्षितः. क्रसितस्कपितस्तपितोत बितच्छत विकस्ता विस्त्रुशंस्त्रु शास्त्र तरुतृ तरुतृ वरुतृ वरुतृ वस्त्री रुज्व लितक्षरी वरुत्री रुज्वलिति शरीति वरुत्री रुज्वलिति शरीति क्षमिति वमित्यमि वमितीति च. अस्तु महोदय. वमित्यमितीति च. इति वमिति इति च join together वमिति इति च. अस्तु. वमित्यमिति वमित्यमितीति च. ओ वमित्यमितीति च आर्धधातुकत्वे एत्वलादेः. अग्रे गच्छतु महोदय. धन्यवादः. स्नुक्रमो अनात्मने पदनिमित्ते गृहो लिटि दीर्घः वृतो वा न लिहि सिचि च परस्मै न लिहि लिनि सिचि च परस्मै पदेषु इत्सनि
धन्यवादः धन्यवादाः। महोदय। धन्यवादः। अहं प्रयत्नं रविचन्दर् करोमि महोदय, सम्यक् क्षम्यताम्। चिन्ता नास्ति तद् क्षन्तव्यमिति किमपि नास्ति, अभ्यासः कार्यः तावत्। धन्यवादाः तस्मात् रविचन्द्रन् कर्तव्यः महोदय। महोदय। निश्चयेन करोमि। 41 Okay. 41. 40 It's a niva lingi sachoratmanepadesho ऋतश्च संयोगा देहे lingi तत्र लिङ्सिचो लिङ्सिचो correct that font is not proper. correct विस्मृतवान् लिङ्सिचोरात्मनेपदेशो ऋतश्च संयोगा देहे स्वरति सूति सूयति धूम्यूदितो वा रधादिभ्यश्च निरः कुशः अन्निष्ठायां तीष सह लुभरुषरिषः सनीवन्तर्दभ्रस्जदम्बुश्रिस्. I'm sorry, the mobile has this thing, that place. सनीवन्तर्दभ्रस्जदम्बुश्रिस्प्रयूर्णु भरज्ञपि सनां क्लिशक्त्वा निष्ठयोः ऊङश्च वसति क्षुधोरिट् अंचेः पूजायां लुभो विमोहने जृव्रश्च्योक्त्वि उदितो वा सेसिचिकृच कृतच्छृतच्छृदत्रिदनृतः सेसिचिकृतच्छृतच्छृदत्रिदनृतः गमेरिट्परस्मैपदेशो न वृद्भ्यश्चतुर्भ्यः तासि च क्लिपः अचस्तास्वत्. धन्यवाद. नेक्स्ट अपर्णा भगिनी, अपर्णा रामनाथन। नमस्ते जी। 61 खलु? आमाम्। अचस्तास्वत्थल्यनिठो नित्यम् उपदेशे त्वतः ऋतो भारद्वाजस्य बभूतात तन्थ जगृम्भवर्तेहि इगमे विभाषा सृजिदृशोः इडत्यर्तिव्यवतीनां वस्केकाजाद्धासां वस्वेकाजाद्धसां विभाषागमन वेगं गच्छति विभाषागमनविधविषां विभाषागमहनविधविषां सन्निसं सनिवासं ऋद्धनोऽस्ये अंजेसिचि स्तुसुदूंच्भ्यः परस्मैपदेषु यमरमणमातां सक्ष स्मिपूरञ्ज्वशां सनि किरश्च पञ्चभ्यः रुधादिभ्यः सार्वधातुके इषस्से इडजनोर्ध्वे च ईशस्से ईडजनोर्ध्वे च दीर्घ ईशस्से ईडजनोर्ध्वे च लिङ्गः अनन्त्यस्य अथो येयः अथो डिथः। धन्यवादः भगिनी, धन्यवादः। अलम्। नेक्स्ट हेमावती भगिनी। अहं कण्ठस्थी न कृतवती, पठामि। चिन्ता नास्ति, इदानीं केवलं पठनार्थम्। अस्तु। आतोङ्गितः आनेमुख ईदासः अष्टन् आविभक्तौ रायो हलि
युष्मदस्मदोरनादेशे द्वितीयायाञ्च प्रथमायाश्च द्विवचने भाषायां योछि स्क्रोल करती वा करोति वा शेषे लोपः मपर्यन्तस्य युवावौ द्विवचने यूयवयौ जसि त्वाहौ सौ तुभ्यमह्यौ ङयि तव ममौ ङसि त्वमावेकवचने प्रत्ययोत्तरपदयोश्च त्रिचतुरो स्त्रियान्ति सृच तिसृचतसृ स्क्रोल करोति वा अचिरऋतः धन्यवादाः जराया भगिनि धन्यवादः धन्यवादाः महोदय धन्यवादः सम्यक् उक्तं नेक्स्ट् सन्दालपद्मावती भगिनि जराया जरसंज्ञतरस्यां चदादीनां किमः कः तिहोः क्वाति तदोस्स सावनन्त्ययोः अदस औ सुलोपश्च इदमो मह दश्च यहसौ इदोय् पुंसि अनाप्यकः हलिलोपः मृजेर्वृद्धिः अचोन्निति अत उपधायाः तद्दितेष्वचनमादेः इति च सिचि प्रभावितसंज्ञचस्तास्वदातो जराय अष्टादश इति पाणिनीयसूत्रपाठे सप्तमाध्याये द्वितीयः पादः सम्यक् धन्यवादः सम्यक् उक्तं धन्यवादाः before we go to this Devrata I have memorized completely. Yes, Madhya. Okay. So I'll ask in middle. Yes, In between Madhya. Okay. That I'll ask in between. Okay, Madhya. सिचे प्रभावित क्षम्यताम् सिचे वृद्धिः परस्मैपदेषु अतोल्रान्तस्य पदव्रजहलन्तस्याचः नेटि स्म्यन्तक्षणस्वसजागृनिष्वेदितां ऊर्णोतेर्विभाषा अतो हलादेर्लभोः महोदय कृसृभृवृस्तुद्रुसृष्टवो लिटि स्वेदितो निष्ठायां महोदय क्षुब्धस्वान्तध्वान्तलग्नं लिष्टविरेब्धपाण्डबाढानिमन्तमनस्तमःसक्ता विस्पष्टस्वरानायासभृशेषु त्रिशिशसि वै यात्ये दृढस्थूलबलयोः प्रभौ परिवृढः नेरध्ययने वृत्तं वादान्तशान्तपूर्णदस्तस्पष्टच्छन्नज्ञप्ताः ऋष्यमत्वरसङ्कृश महोदय स्नुक्रमो रणात्मनेपदनिमित्ते ग्रहोलिटि दीर्घः पृतो वा न लिङि सिचि च परस्मैपदेषु इत्सनिव लिङ्सि च महोदय नवृद्भ्यश्चतुर्भ्यः तासि च क्लुपः अतस्तास्वत्थल्यनिटो नित्यम् उपदेशे त्वतः ऋतो भारद्वाजस्य बभूता योचि शेषे लोपः अपर्यन्तस्य इदोय् पुंसि अनाप्यकः हलिलोपः मृजेर्वृद्धिः तव ममौ ङसि त्वमावेकवचने प्रत्ययोत्तरपदयोश्च त्रिचतुरो स्त्रियान्ति सृचतस्र अचिरऋतः त्रिचतुरो स्त्रियान्ति सृचतस्र अचिरऋतः Don't stress there. त्रिचतुरो स्त्रियान्ति सृचतस्र
तीसरे च तस्र महोदय त्रिचतुरो स्त्रियां तिसृ च तसृ अचिर ऋतः जराया जरसन्न्य तदोस्सः महोदय तदोस्सः तदोस्ससावनं तदोस् तदस औसुलोपश्च तदोस्सः क्षम्यतां महोदय तदस औसुलोपश्च aha क्षम्यतां first tell तद तदोस्ससावनन्त्ययोः अदस औसुलोपश्च इदमोमः इदमोमः योचि शेषलोपः अपर्यन्तस्य तदोस्ससावनं त्यजोः तदोस्ससावनन्त्ययोः अदस औसुलोपश्च इदमोमः दश्च दश्च यस्सौ इदोय् पुंसि अनाप्यकः हलिलोपः मृजेर्वृद्धिः अचोइनिति अचोन्यनिति तद्धिते अचोङ्निति अचोन्यति पुनः अचोन्यति पुनः वदतु अचोन्यति अचोन्यति तद्धितेष्वच किति च सिचि अत उपदाजाः you missed one सूत्र क्षम्यतां महोदय अचोन्यति अत उपधायाः तद्धितेष्वमादेः किति च चिप्रभावित्सन्न्यचस्ता स्वतातो जराया 18 इति पाणिनीयसूत्रपाठे सप्तमाध्याये द्वितीयः पादः इतोपि अन्ते अभ्यासः करणीयः last few sutras you need to practice more अस्तु महोदय okay धन्यवादाः धन्यवादः महोदय सम्यक् उक्तं धन्यवादः महोदय धन्यवादाः so those who would like to see and chant kindly raise your hands ज्योत्सना भगिनी नमस्ते महोदय नमस्कारः प्रथमतरः खलु आम् अथ पाणिनीयसूत्रपाठे सप्तमाध्याये द्वितीयः पादः सिचिवृद्धिः परस्मैपदेषु अतोल्रान्तस्य वदव्रजहलन्तस्याचः नेटि श्वसजागृनि एकवारं वक्तुम् अनुवदामि वा म्यन्तक्षणस्वज जागृनिष्वेदिताम् ऊर्णोतेर्विभाषा अतो हलादेर्लघोः नेङ्वशीकृति तितुत्र तथा शिशुसरकसेषु च एका च उपदेशेऽनुदात्तात् श्युकः किति तावदेव वा किं शुकः किति शिरुकः किति सनिग्रहगृहोश्च सनिग्रहगृहोश्च ग्रहगुहोश्च not गृह क्षम्यतां महोदय सनिग्रहगुहोश्च कृसृभृवृस्तुदृसृश्रवो लिटि श्वीदितो निष्ठायां यस्य विभाषा आदितिश्च
विभाषाभावादिकर्मणोः विरिब्धपाण्डबाढानि मन्थमनस्तमसक्ता विस्पष्टस्वरानायासभृशेषु धृशिशश्रीवैयास्त्ये दृढस्थूलबलयोः प्रभौ परिवृढः कृच्छ्रगहनयो अलं भगिनि धन्यवादः धन्यवादाः नेक्स्ट् गोदा भगिनि प्रभो परिवृढः कृच्छ्रगहनयोः कषः घुषिरविशब्दने अर्धे संनिविभ्यः अभेश्चाविदूर्ये नेरध्ययने वृत्तं वादान्तशान्तपूर्णदस्तस्पष्टच्छन्नज्ञप्ताः ऋष्यमत्वरसङ्घुषा स्वनां ऋषेर्लोमसु अपचितश्च हृह्वरेश्छन्दसि अपरिह्वृताश्च सोमेह्वरितः ग्रसितस्कभितस्तभितोत्तभितचत्तविकस्ता वरुत्रीरुज्ज्वलिति क्षरिति क्षमिति वमित्यमितीति च आर्धधातुकस्येड्वलादेः शुक्रमोरणात्मने पदनिमित्ते ग्रहोलिटि दीर्घः बृहतो वा न लिङि सिचिदपरस्मैपदेषु इत्सनि वा धन्यवादाः समयोक्तं सोनिया भगिनि नमस्ते नमस्कारः लिङ्सिचोरत्मने पदेषु ऋतश्च संयोगादेः ऋतश्च संयोगात् ऋतश्च संयोग so there ऋतश्च don't ऋतश्च संयोग it is not ऋतश्च संयोग ऋतश्च संयोगादेः स्वरति सूति सूयति थून्यूदितो वा रथादिभ्यश्च निरः कुशः इङ्निष्ठायां तीषसः लुभरुषऋषः सनीवन्तर्धभ्रजदम्भु श्रीस्वृयुर्नो भारज्ञपिसानाम् This is difficult. क्लिशः क्वानिष्ठयोः पुंश्च वसति क्षुद्धोरिति अन्त्यः पूजायां लुभो विमोहने जृम्भ्रस्त्योः त्वि उदितो वा सेसिचिकृतच्छृतच्छृदत्कृदन्नृतः गमेरिति परस्मैपदेषु गमेरिट् गमेरित् इट् गमेरिट् परस्मैपदेषु नवृद्भ्यश्चतुर्भ्यः तासि च क्लृपः अचस्तास्वत्थल्यनितो नित्यम् उपदेशे धन्यवादाः भगिनि धन्यवादः राघवेन्द्र राव महोदय राम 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 आं श्रूयते अचस्तस्वात्थल्यनिटो नित्यम् अचस्तास्वत्थल्यनिटो नित्यम् उपदेशे त्वतः कृतो भारद्वाजस्य बभूथा ततन्थ जगृह्मवर्थेति निगमे विभाषासृजिदृशोः इडत्यर्थिव्ययतीनां वस्वेकाजाध्वसां विभाषागमहनविदविषां सनिं सनिवांसं ऋद्धनोऽस्ये अञ्जेसिचि महोदय I am unable to hear you. सुसुधूप्य परस्मैपदेषु यमरमनमातां सक्च स्मिपुङ्ग्रञ्ज्वशां सनि किरश्च पञ्चभ्यः रुदादिभ्यः सार्वधातुके ईशस्ये ईडजनोर्ध्वे च
लिङ्गस्सलोपोऽनन्त्यस्य अतो येयः आतोङितः आनेमुक ईदासः। अलम् अलम् महोदय, धन्यवादाः, सम्यक् उक्तम्। धन्यवादः। नेक्स्ट् त्रिपुरसुन्दरी भगिनी। हरि ओं महोदय। अष्टन आविभक्तौ रायो हलि युष्मदस्मधोरनादेशे द्वितीयायाश्च प्रथमायाश्च द्विवचने भाषायां योचि शेषे लोपः मपर्यन्तस्य युवावौ द्विवचने युयवयौ झसि त्वाहौ सौ तुभ्यमह्यौ ङयि त्वममौ ङसि तव ममौ ङसि त्वमावेकवचने प्रत्ययोत्तरपदयोश्च त्रिचतुरो स्त्रियां तिसृ चतस्र अचिररितः जराया जरसन्। धन्यवादाः, सम्यक् उक्तम्। Anyone else who would like to chant? Kindly raise your hand. Meghraj Bhagini. जराया जरसन्यतरस्यां त्यदादीनामः किमः कः कूतिहोः क्वाति तदोसः सावनन्तयोः अदस औसुलोपश्च इदमो महा यः सौ दश्च यः सौ इदोय पुंसि अनाप्यकः हलिलोपः मृजेर्वृद्धिः अचैणिति अत उपधायाः तद्धितेष्वचामादेः किति च सिचि प्रभौ इट्सनि अचस्तास्वत् आतो जराया अष्टादश इति पाणिनीय सूत्रपाठे सप्तमाध्याये द्वितीयः पादः। अस्तु, धन्यवादाः। पाठयितुं शक्यते वा महोदय? आवृत्तिः समाप्ता। स्नेहः अस्ति वा विहान अस्ति वा? स्नेहः अस्ति वा? अस्तु, उभावपि स्तः। उभावपि स्तः। अथ पाणिनीयसूत्रपाठे सप्तमाध्याये तृतीयः पादः। अथ पाणिनीयसूत्रपाठे सप्तमाध्याये तृतीयः पादः। अथ पाणिनीयसूत्रपाठे सप्तमाध्याये तृतीयः पादः। देविका शिंशपादित्यवाड्दीर्घसत्रश्रेयसामात् देविका शिंशपादित्यवाड्दीर्घसत्रश्रेयसामात् देविका शिंशपादित्यवाड्दीर्घसत्रश्रेयसामात् केकयमित्रयुप्रलयानां यादेर्यः केकयमित्रयुप्रलयानां यादेर्यः केकयमित्रयुप्रलयानां यादेर्यः नैवाभ्यां पदान्ताभ्यां पूर्वौ तु ताभ्यामैच नैवाभ्यां पदान्ताभ्यां पूर्वौ तु ताभ्यामैच नैवाभ्यां पदान्ताभ्यां पूर्वौ तु ताभ्यामैच द्वारादीनां च न्यग्रोधस्य च केवलस्य न्यग्रोधस्य च केवलस्य न कर्मव्यतिहारे न कर्मव्यतिहारे स्वागतादीनां च स्वादेरिनि पदान्तस्यान्यतरस्याम् उत्तरपदस्य अवयवादृतोः सुसर्वार्धाज्जनपदस्य
दिशो मद्राणां दिशो मद्राणां प्राचाङ्ग्रामनगराणां प्राचाङ्ग्रामनगराणां सङ्ख्यायाः संवत्सरसङ्ख्यस्य च सङ्ख्यायाः संवत्सरसङ्ख्यस्य च वर्षस्या भविष्यति वर्षस्या भविष्यति परिमाणान्तस्या संन्यासाणयोः परिमाणान्तस्या संज्ञाषाणयोः जे प्रोष्ठपदानां ये प्रोष्ठपदानां हृद्भगसिन्ध्वन्ते पूर्वपदस्य च हृद्भगसिन्ध्वन्ते पूर्वपदस्य च अनुशतिकादीनां च अनुशतिकादीनां च देवताद्वन्द्वे च देवताद्वन्द्वे च नेन्द्रस्य नेन्द्रस्य परस्य दीर्घाच्च दीर्घाच्च वरुणस्य प्राचान्नगरान्ते प्राचान्नगरान्ते जङ्गलधेनुवलजान्तस्य विभाषितमुत्तरम् जङ्गलधेनुवलजान्तस्य विभाषितमुत्तरम् अर्धात् परिमाणस्य पूर्वस्य तु वा अर्धात् परिमाणस्य पूर्वस्य तु वा नातः परस्य प्रवाहणस्य ढे तत्प्रत्ययस्य च नयः शुचीश्वरक्षेत्रज्ञकुशलनिपुणानां यथा पुरयोः पर्यायेण यथा तथा पुरयोः पर्यायेण हनस्तोचिन्नलोः हनस्तोचिन्नलोः आतोयुक्चिन्कृतोः नोदात्तोपदेशस्यमान्तस्यानाचमेः नोदात्तोपदेशस्य जनिवध्योश्च अर्तिह्रीव्लीरीक्नूयीक्ष्माय्यातां पुग्नौ अर्तिह्रीव्लीरीक्नूयीक्ष्माय्यातां पुग्नौ शाच्छासाह्वा व्यावेपाञ्युक् वो विधूननेजुक् लीलोर्नुग्लुकौ अन्यतरस्यां स्नेहविपातने धियो हेतुभयेषुक् स्फायो वः शदेरगतौतः रुहः पोन्यतरस्यां प्रत्ययस्थात् कात् पूर्वस्यात इदाप्यसुपः
पूर्वस्यात् इदाप्यसुपः प्रत्ययस्थात् कात् पूर्वस्यात् इदाप्यसुपः नयासयोः नयासयोः उदीचामातस्थाने यकपूर्वायाः उदीचामातस्थाने यकपूर्वायाः हस्त्रैषाजाज्ञाद्वास्वानैपूर्वाणामपि हस्त्रैषाजाज्ञाद्वास्वानन् पूर्वाणामपि अभाषितपुंस्काच्च अभाषितपुंस्काच्च आदाचार्याणाम् आदाचार्याणाम् हस्येकः तस्येकः इसुसुक्तान्तात् कः इसुसुक्तान्तात् कः चजोः कुघिण्यतोः चजोः कुघिण्यतोः न्यङ्क्वादीनाञ्च न्यङ्क्वादीनाञ्च होहन्ते निन्नेषु होहन्ते निन्नेषु अभ्यासाच्च अभ्यासाच्च हेरचङि हेरचङि संलिटोर्जेः संलिटोर्जेः विभाषाचेः विभाषाचेः नक्वादेः नक्वादेः अजिव्रज्योश्च अजिव्रज्योश्च भुजन्युब्जौ पाण्युपतापयोः भुजन्युब्जौ पाण्युपतापयोः प्रयाजानुयाजौ यज्ञाङ्गे प्रयाजानुयाजौ यज्ञाङ्गे वञ्चेर्गतौ वञ्चेर्गतौ ओक उचःके ओक उचःके न्य आवश्यके न्यावश्यके यजयाच रुच प्रवचर्चश्च यजया च रुच प्रवचर्चश्च वचो शब्दसंज्ञायाम् वचो शब्दसंज्ञायाम् प्रयोज्यनियोज्यौ शक्यार्थे प्रयोज्यनियोज्यौ शक्यार्थे भोज्यं भक्ष्ये भोज्यं भक्ष्ये घोर्लोपोलेटिव घोर्लोपोलेटिव ओतश्यनि ओतश्यनि क्षस्याचि क्षस्याचि लुग्वादुहदिहलिह गुहामात्मनेपदे दन्त्ये लुग्वादुहदिहलिह गुहामात्मने पदे दन्त्ये लुग्वादुहदिहलिह गुहामात्मने पदे दन्त्ये क्षमामष्टानां दीर्घश्यनि क्षमामष्टानां दीर्घश्यनि शिवुक्लमुचमां शिति ष्टिवुक्लमुचमां शिति क्रमः परस्मैपदेषु क्रमः परस्मैपदेषु इषुगमियमाञ्चः इषुगमीयमाञ्छः वाघ्राधुमास्थाम्नादान् दृश्यर्ति सर्ति सदसदां पिब जिग्रधमतिष्ठमनयच्छ पश्यर्चद्धौषीयसीदाः पाघ्राध्मास्थाम्नादान् दृश्यर्ति सर्ति शतसदां पिब जिघ्रधमतिष्ठमनयच्छ पश्यर्चधौषीयसीदाः पाघ्राध्मास्थाम्नादान् दृश्यर्ति सर्ति शतसदां पिब जिघ्रधमतिष्ठमनयच्छ
पश्यच्छ धौषीयसीदाः न्याजनोर्जा न्याजनोर्जा त्वादीनां ह्रस्वः त्वादीनां ह्रस्वः मीनातेर्निगमे मीनातेर्निगमे मिदेर्गुणः मिदेर्गुणः जुसि जुसि च सार्वधातुक आर्धधातुकयोः सार्वधातुकार्धधातुकयोः अस्माभिः एवं वक्तव्यं सार्वधातुकार्धधातुकयोः सार्वधातुकार्धधातुकयोः जाग्रो विचिन्नल् जाग्रो विचिन्नल् जाग्रो विचिन्नल् पुगन्तलघूपधस्य च पुगन्तलघूपधस्य च नाभ्यस्तस्याचिपिति सार्वधातुके नाभ्यस्तस्याचिपिति सार्वधातुके भूसुवोस्तिङि उतो वृद्धिर्लुकि हलि उतो वृद्धिर्लुकि हलि ऊर्णोतेर्विभाषा ऊर्णोतेर्विभाषा गुणो पृक्ते गुणो पृक्ते गृणः इम् तृणः इम् ब्रुव ईट् ब्रुव ईट् यङो वा यङो वा तुरुस्तु संयमः सार्वधातुके तुरुस्तु संयमः सार्वधातुके अस्ति सिचो पृक्ते अस्ति सिचो पृक्ते बहुलं छन्दसि बहुलं छन्दसि रुदश्च पञ्चभ्यः रुदश्च पञ्चभ्यः अड्गार्ग्यगालवयोः अड्गार्ग्यगालवयोः अधः सर्वेषाम् अधः सर्वेषाम् अतो दीर्घो यञि सुपि च बहुवचने झल्येत् बहुवचने झल्येत् ओसि च आङि चापः सम्बुद्धौ च अम्बार्थनद्योर्ह्रस्वः अम्बार्थनद्योर्ह्रस्वः ह्रस्वस्य गुणः जसि च ऋतोनि सर्वनामस्थानयोः घेर्निति आण्णद्याः याडापः सर्वनाम्नस्याढ्रस्वश्च विभाषा द्वितीया तृतीयाभ्याम् विभाषा द्वितीया तृतीयाभ्याम् ङेरां नद्यां नीभ्यः इदुद्भ्याम् औत् अच्छघेः आङोनास्त्रियाम् आङोनास्त्रियाम्
Devika devata sphayo bhujaminate rato dirgho vimshatihi. देविका देवता स्फायो भुजमीनाते रतो दीर्घो विंशतिः देविका देवता स्फायो भुजमीनाते रतो दीर्घो विंशतिः इति पाणिनीय सूत्र पाठे सप्तमाध्याये तृतीयः पादः इति पाणिनीयसूत्रपाठे सप्तमाध्याये तृतीयः पादः इति पाणिनीयसूत्रपाठे सप्तमाध्याये तृतीयः पादः Excellent chanting by Sneha Bhagini. Dhanyavadaः. धन्यवादः We have completed the 4 classes of teaching of Saptamadhyaya Tritiya Pada. Next we will be starting 7.4. Meanwhile, we can do the Abhyasa of 7.3. So we will be doing, as already told, we will be doing 4 classes of teaching of the same sutras, full pada. Full pada will be what we will be teaching. 4 times we will teach. First time will be very acute split to the word level. Second line will be 1 or 2 words together. Third time will be almost 3/4 sutra. Fourth time will be full sutras with all the sandhis done. That is how we will be teaching the 4th time. So 4th time, no splits will be there. The 4th class. 4th class is the class where you will get the ability, if you have not studied for, you will get the ability to do the full sutra as far as possible. So this is how we are going by God's grace. So kindly, all of you, please attend regularly, practice these sutras, and by heart these sutras as and when possible. So we will, after the 7th Adhyaya, 4th Pada, we will continue to the Abhyasa. 8th Adhyaya is a small Adhyaya. It will also get over by God's grace quickly. So that is why, see, at the end of 8th Adhyaya, you can feel happy that you have by hearted 4 Adhyayas of Ashtadhyayi. So that doesn't mean it is 50%, because the number of sutras in the other Adhyayas are more. So, but we have done the smaller Adhyayas with number of sutras being less. That will give us a confidence to do the bigger Adhyayas. Once we do the chanting, recitation of these smaller Adhyayas, and we go ahead, it will give confidence to go for the bigger Adhyayas with more sutras. So this is how the teaching pattern which elders have followed. So we are following what elders have done to us. So same thing we are doing. Kindly practice these sutras as much as possible. We will meet in the next class. I think there's only 2 or 3 more minutes. So next class we can practice 5.3. येनाक्षरसमहं नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः. लोकाः समस्ताः सुखिनो भवन्तु. सर्वेभ्यः नमस्कारः. राम राम राम. Next class, please, since we are having the meeting, please, if you can, please share your cameras and your faces. It will motivate us. For teachers, if I see you all, it will motivate me. Nothing else motivates a teacher than seeing the face of a student. So that is the greatest motivation for me. Kindly do next class. Kindly do. Now also, I think many people have opened up. I can see your face. Thank you very much for that. Jyotsna Bhagini, Hemavati Bhagini, Muttulakshmi Bhagini, Sampurnam Bhagini, Sandala Vyasa Mahabharata, our children, then Deva Vrata. Very good, very good. I met you, Guruji, in California last year. Yes. God's grace, we are all together. In this journey, we are all together. So when I see you, I get motivated. So I feel young. I feel that I should also do a lot of abhyasa. Right from Sri Vidya to everybody in this group, everybody are inspiration for me.
Sonia Bhagini is very regular. She has not missed even a single class. So everybody, and Sushila Bhagini is always an inspiration for me. So she is always there. Akila Bhagini, she and her daughter, they are studying Ashtadhyayi. They are doing Vyakarana studies. Muthulakshmi Bhagini is also doing. Aparna Ramanathan. Okay, very good. I'm seeing you also. Sharada Murthy, very good. She is our inspiration for all the courses. She is almost like a Vyoman only, Sharada Bhagini. She is by default, I think, she is Vyoma person only. She will answer all the questions related to Vyoma. Ramakrishna Mahodaya, very happy to see you. Vijaya Hetirajan, I have not seen you from long. Vijaya Bhagini, she is there. She's got lot of qualifications. She is very dedicated. Geeta Kishore Bhagini, Raghavendra Rao Mahodaya, very good. Very happy to see you. Everybody. So Goda Bhagini, Goda is there. Goda is a very sincere student. She is studying. Anne Bhagini, I think Anne is also very sincere. Aparajita, Rama Devi. Long time I have not seen Bharanishwari. So once in some of the assignments I've seen her. No, I have not seen her long time. Sri Ranjani Mohan Ram. Our children Meenakshi and Abhirami, they are also there. So very nice. So it is at least I had a darshan of all the. See, your by chanting your names once only, our Ashtotra Shatanama is over. That to all Devis and Devatas, that is the beauty of our Sanatana Dharma. Tripura Sundari Bhagini, she is very active. So, okay. Dhanyawad. Dhanyawada. Dhanyawada. Mahodaya. Dhanyawada. Mahodaya, I do have a doubt in second pada, Mahodaya. Second padava, solva. In the ending, like 14th or 15th, Mahodaya. Sorry. 114 or 115, Mahodaya. Ajon Niti, Mahodaya told, and in the audio there is Ajon Niniti. Niniti, yes. Ajon Niniti. Say there is a cha-cha jaja na there. There is a ta-ta-ta-ta na there. Both you have to pronounce. That's all. So, okay, Mahodaya. That's all. In the audio, they would have done it rightly. That is how it should be done. And in the third pada, Mahodaya, in the 10th sutra, in the web ashtadhyaya.com, they have written Uttara Padasya, but in the audio it is Uttara Padasya cha. So, Uttara Padasya is the sutra in the book Pustakam. I will see, I will confirm that, whether cha is to be taken on. Okay, Mahodaya. Dhanyawada. Dhanyawad. Okay, we will end the class. Sarvebhya namaskaraha. Ram Ram.